सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। पूर्वं यदा भारते मोगलसाम्राज्यम् आसीत् तस्मिन् समये अप्रतिमवीरः दुर्गादासराथोडः इति कश्चन दलपतिः आसीत्। कथञ्चित् दुर्गादासः मारणीयः इति मोगलजनाः चिन्तयन्तः आसन्। प्रयत्नमपि कृतवन्तः ते, परन्तु ते सफलाः न अभवन्। कदाचित् दुर्गादासः पुण्यक्षेत्रस्य दर्शनार्थं दक्षिणभारतम् आगतवान्। एकस्यां रात्रौ तेन कस्यचित् मराठदलपतेः गृहे वासः करणीयः अभवत्। सः दलपतिः मोगलचक्रवर्तिनः आस्थाने उद्योगी। बहुभ्यः दिनेभ्यः निद्रा न कृतः आसीत् दुर्गादासेन, अतः तस्यां रात्रौ सः गाढां निद्रां प्राप्तवान्। सुप्तं दुर्गादासं दृष्ट्वा सः गृहस्वामी दलपतिः चिन्तितवान्, एतं दुर्गादासं मारयामि चेत् महाराजः मह्यं प्रभूतं धनं यच्छेत्, पदोन्नतिः अपि लभ्येत। धनिकतां प्राप्तुम् अयं सरलः मार्गः। एतादृशः अवसरः मम जीवने पुनः न लभ्येत इति। एवं विचिन्त्य सः गृहस्थः खड्गं स्वीकृत्य तं दुर्गादासं मारयितुम् उद्युक्तः अभवत्। तावती काले तस्य पत्नी धावन्ती तत्र आगत्य तस्य हस्ततः खड्गम् आकृष्य, धिक् तव जन्म, अद्य भवान् मराठवंशस्य मानं धूलिसात् कृतवान्। भवतः एतादृशेन कृत्येन सर्वैः मराठवीरैः शिरः अवनमनीयम् अभवत्। भवादृशस्य कुपुत्रस्य कुलद्रोहिणः पत्नी भूत्वा क्षणमपि अहं जीवितुं न इच्छामि। अपमानस्य अपेक्षया मरणमेव वरम् इति उक्त्वा तेनैव खड्गेन स्वहृदयं विदारितवती। वंशगौरवरक्षिकायाः तस्याः जीवनपुष्पं भगवतः पदतले समर्पितम् अभवत्।